नमो भगवते वासुदेवाय। अथ उद्यापनानन्तरं व्रतनियममोक्षणम् उच्यते। वाल्मीकिरुवाच अशेषपापनाशार्थं गरुडध्वजतुष्टये गृहीतनियमत्यागश्चोच्यते विधिपूर्वकः। नक्तभोजी नरो राजन् ब्राह्मणान् भोजयेदथ अयाचिते व्रते चैव स्वर्णदानं समाचरेत्। अमावास्याशनो यस्तु प्रदद्याद्गां दक्षिणां धात्रीस्नानं नरो यस्तु दधिवा क्षीरमेव च। फलानां नियमे राजन् फलदानं समाचरेत्। तैलस्थाने घृतं देयं घृतस्थाने पयस्तथा। धान्यानां नियमे राजन् गोधूमान् शालितण्डुलान् भूमौ च शयने राजन् सतूलीं सपरिच्छदां। सुखदां चात्मनोऽन्यस्य ह्यन्तर्यामी प्रियोजनः। पत्रभोजी नरो यस्तु भोजनं घृतशर्कराम्। मौने घण्टां तिलांश्चैव स हिरण्यान् प्रदापयेत्। दम्पत्योर्भोजनं चैव सस्नेहं च सुभोजनम्। नखकेशधरो राजन् आदर्शं दापयेत् बुधः। उपानहौ प्रदातव्ये उपानः विवर्जनात्। लवणस्य परित्यागे दातव्या विविधा रसा। दीपदाने नरो दद्यात् पात्रयुक्तं च दीपकम्। अधिमासे नरो भक्त्या स वैकुण्ठे वसेत् सदा। दीपं च सघृतं ताम्रं काञ्चनीवर्ति संयुतम्। फलमात्रं प्रदेयं स्याद् व्रतसम्पूर्णहेतवे एकान्तरोपवासे च। कुम्भानष्टौ प्रदापयेत् सवस्त्रान् काञ्चनोपेतान् मृण्मयानथ काञ्चनान्। मासान्ते मोदकान् 30 छत्रोपानः संयुतान्। अनड्वान्स् च प्रदातव्यो धौरेयस्तु धुरिक्षमः। सर्वेषामप्यलाभे च यथोक्तकर्मं करणं विना। सर्वेषामप्यलाभे च यथोक्तकरणं विना। द्विजवाक्यं स्मृतं राजन् सम्पूर्णव्रतसिद्धिदम्। एकान्नेन नरो यस्तु मलमासं निषेवति। चतुर्भुजो नरो भूत्वा स याति परमां गतिम्। एकान्नान्नापरं किञ्चित् पवित्रमिह विद्यते। एकान्नान्मुनयः सिद्धाः परं निर्वाणमागताः। अधिमासे नरो नक्तं यो भुङ्क्ते स नराधिपः। सर्वान् कामानवाप्नोति नरो नैवात्र संशयः। पूर्वाह्ने भुञ्जते देवा मध्याह्ने मुनयस्तथा। अपराह्णे पितृगणाः स्वात्मार्थस्तु चतुर्थकः। सर्ववेलामतिक्रम्य यस्तु भुङ्क्ते नराधिपः। ब्रह्महत्यादि पापानि नाशं यान्ति जनाधिपः। नक्तभोजी महीपाल सर्वपुण्याधिको भवेत्। दिने दिने श्वमेधस्य फलं प्राप्नोति मानवः। तस्मिन् विवर्जयेन्माश मधिमासे हरिप्रिये। सर्वस्मान् मुच्यते पापात् विष्णुलोकं स गच्छति। तिलयन्त्राणि पापात्मा कुरुते ब्राह्मणोऽपि सन्। तिलानां संख्यया राजन् स वै तिष्ठति रौरवे। चाण्डालयोनिमाप्नोति कुष्ठरोगेण पीड्यते। शुक्ले कृष्णे नरो भक्त्या द्वादशीं समुपोषयेत्। शुक्ले कृष्णे नरो भक्त्या द्वादशीं समुपोषयेत्। आरुह्य गरुडं याति
नरो भूत्वा चतुर्भुजः सदेवैः पूज्यमानोऽपि ह्यप्सरो गणसेवितः दशमीं द्वादशीं चैव एकभुक्तं च कारयेत् प्रीयते देवदेवस्य नरः स्वर्गमवाप्नुयात् भक्त्या च सर्वदा राजन् दर्भकूर्चं न वर्जयेत् दर्भेण मार्जयेत् यस्तु पुरीशं मूत्रमेव च श्लेष्माणं रुधिरं वापि विष्ठायां जायते कृमिः पवित्राः परमा दर्भा दर्भहीना वृथा क्रियाः दर्भमूले वसेद् ब्रह्मा मध्ये देवो जनार्दनः दर्भाग्रे तु ह्युमानाथस् तस्माद् दर्भेण मार्जयेत् न दर्भान् उद्धरेत् शूद्रो न पिबेत् कपिलापयः पत्रमध्ये न भुञ्जीत ब्रह्मपत्रस्य भूपते नोच्चरेत् प्रणवं मन्त्रं पुरोडासं न भक्षयेत् नासनं नोपवीतं च नाचरेद् वैदिकीं क्रियां निर्विद्याचरणं कुर्वन् पितृभिः सह मज्जति पतन्ति नरके घोरे यावदिन्द्राश्चतुर्दश पश्चात् स कौक्कुटीं योनिं सूकरीं वानरीं च वा एतस्मात् कारणात् शूद्रः प्रणवं वर्जयेत् सदा नमस्कारेण विप्राणां शूद्रो नश्यति भूमिप एतत् कृत्वा महाराज परिपूर्णं व्रतं चरेत् अदत्त्वा दक्षिणां वापि नरकं यान्ति वै नराः व्रतवैकल्यमासाद्य ह्यन्धः कुष्ठी प्रजायति धरामराणां वचनैर्नरोत्तमः दिवौकसां वै पदमाप्नुवन्ति नोल्लङ्घयेत् भूपवचांसि तेषां श्रेयोभिकामी मनुजः स विद्वान् इदं मया धर्मरहस्ययुक्तं श्रेयस्करं पापविमर्दनं च फलप्रदं माधवपुष्टिहेतुः पठेच्च नित्यं मनसोऽभिरामं यः शृणोति नरो राजन् पठते वापि सर्वदा स याति परमं लोकं यत्र योगीश्वरो हरिः। इति श्रीबृहन्नारदीय पुराणे पुरुषोत्तममासमाहात्म्ये श्रीनारायणनारदसंवादे गृहीतनियमत्यागो नाम षड्विंशोऽध्यायः। श्रीपुरुषोत्तमार्पणमस्तु।